सजाम्यहमृद्धि सर्वादमे गृहा गंधद्वारान् दुराधर्षान् नित्यपुष्टा करिषिणी ईश्वरेकं सर्वभूतानां तामिहापक्वये श्रिया मनसकाममाकुतिं वाचः सत्यमसीमहि पशूनां रूपमन्नस्य मये श्री कर्दमेन प्रजा भूता मयि संभव कर्दमाशय मे कुले मातरं पद्मवालिनी आपसृजन्तु स्निग्धा निचिक्री तव स मे गृहे देवी मातरं स्वयं वासय मे कुले आद्रायकरिणी यष्टिं पिङ्गला पद्ममालिनी चन्द्रां हिरण्मये लक्ष्मी जातवेदो महावः आद्रां पुष्करिणी पुष्टिं सुवर्णां हेममालिनी सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो महावः जातवेदो लक्ष्मीमनपगामिनी यस्यां हिरण्यं प्रभोदं गावोदात् स्यास्वान् विन्देयं पुरुषाणः पद्मप्रिये पद्मिनि पद्महस्ते पद्मालये पद्मदलायताक्षी सप्रिये विष्णुमनोनुकूले पत्पादपद्मं मयि सन्निधत्स्वा श्रियै जातश्रिय अनिर्जाजश्रियं वज जरितृभ्यो दधातु श्रियं वसाना अमृतत्वमाय भवन्ति सद्यः समिता श्रिय एवैनन्तश्रिया मा दधाति सन्ततमृजावषट्कृत्यं सन्धत्तं सन्धीयते प्रजया पशुभिः एवं वेदा महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मी प्रचोदयात् ॐ महादेव्यै च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मी प्रचोदयात् भूमिर्भूम्ना ऋक्षं महित्वा उपस्थेते देव्यदि ते किमन्नादमन्ना ध्यायादधे आयङ्गा प्रश्निरक्रमे दशनन्
मातरं पुनः करं च प्रजन् सुवः एकं सद्धामविराजते वा पतङ्गाय से श्रिये प्रत्यस्य वहद्युभिः अस्य प्राणादपान चन्दश्चरतिरोचना यक्ष्यन्महिषस्सुवः यत्वा क्रद्धपरोपमन्युना कल्पमग्ने तत्तव पुनस्त्वोद्दीपयामसि ते मन्यपरा तस्य पृथिवे मनोदघसे आदित्या विश्वे तद्देवावसवश्च समाभरन् मेदिनि देवे वसुन्धरा स्यात् वसुधा देवी वासवी ब्रह्मवर्चसः पितृणां श्रोत्रं चक्षुर्मनः देवी हिरण्यगर्भिणी देवी प्रसोदरी सदने सत्यायने सीता समुद्रवती सावित्री हनो देवी मह्यगी महाधरणी महर्व्यतिष्ठा शृंगे शृंगे यज्ञे यज्ञे विभीषणी इंद्रपत्नी व्यापिनी सुरसिता इहा वायुमती जलसजनी सुगन्धाराजा सत्यंधो परिमेदिनी सपरिधत्तंगाया विष्णुपत्नी महीं देवी माधवी माधवप्रिया लक्ष्मी प्रियसखी नमाम्यच्युतवल्लभा धनुर्धराजै विद्महे सर्वसिद्ध्यै च धीमहि तन्नाधरा प्रचोदयात् धनुर्धराजै विद्महे सर्वसिद्ध्यै च धीमहि तन्नाधरा प्रचोदयात् शृण्वन्ति श्रोणामृतस्य गोपा पुण्यामस्य उपसृणामि वाचम् महीं देवीं विष्णुपत्नीमजूर्या प्रतीचे मे नागं हविषाय जामः त्रेधा विष्णुर्गाय विचक्रमे महीं दिवं पृथिवीमन्तरिक्ष प्रश्रवणे तिश्रव इच्छमाना पुण्यग्रस्वकैयजमानाय कृण्वति कृणाहि कृतवते सविदधाधिपत्यै पयस्वतीरन्तिराशानो अस्तु ृहस्पतिर्मातरेश्वतमाय सन्धुवान
पादा अभिनक्रणन्तु स्तम्भो दिव धरुणः पृथिव्या अस्येषाना जगतो विष्णुपत्नी सन्नो मित्रस्सं वरुणः सन्नो भवत् पर्यमा सन्न इन्द्रो बृहस्पतिः सन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वामेव प्रत्यक्षं ब्रह्म वदिष्यामि कृतं वदिष्यामि सत्यं वदिष्यामि तन्मामवतु तद्वक्तारमवतु अवतु मा अवतु वक्तारम् ॐ शान्ति शान्ति शान्तिः सन्नो मित्रस्सं वरुणः सन्नो भवत्वर्यमः सन्न इन्द्रो बृहस्पतिः सन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वामेव प्रत्यक्षं ब्रह्मावादिश यतमवादिश सत्यमवादिश तन्मामावीत् तद्वक्तारमावीत् आवीन्मा आवीत् वक्तारम् शान्ति शान्ति शान्तिः सहनावतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्ति शान्ति शान्तिः नमो वाचेयाचोदितायाचानुदिता तस्यै वाचे नमो नमो वाचे नमो वाचस्पतये नमऋषिभ्यो मन्त्रकृद्भ्यो मन्त्रपदेभ्यो मामामृषयो मन्त्रकृतो मन्त्रपतय पदा दुर्माहमृषे मन्त्रकृतो मन्त्रपते पदा जगत् शर्म चन्द्रश्च सूर्यश्च शर्म ब्रह्म प्रजापति भूतं वदिष्ये भुवनं वदिष्ये तेजो वदिष्ये यशो वदिष्ये तपो वदिष्ये ब्रह्मवदिष्ये सत्यं वदिष्ये तस्मा अहमिदमुपस्तरणमुपस्तरणमुपस्तरणं मे
समोषा यच्छत समादित्य उदेतु नः शिवानश्यन्त भव सुमृढीका सरस्वती मादे व्यामसन्दृशे क्रीडायैवास्त्व शिवास्त्व मध्वा स्वमन्दो भूयास्त्वमावास्तो क्षेत्स्मक्यवास्तो सभूयास्मान् वेष्टिलं च भयं वेष्मः प्रतिष्ठासि प्रतिष्ठावन्तो भूयास्मम प्रतिष्ठाय क्षेत्स्मक्य प्रतिष्ठस्स भूयात् योऽस्मान् वेष्टिलं च वयम् आवातवाहि भेषजं विवातवाहि चद्रपः सगं हि विश्वभेषजो देवाना दोत इयसे विमौ वातौ वात आसिन्धोरा परावतः रक्षं मे अन्य आवातो परा न्यावातो यद्रपः ततो वातते गृहे मृतस्य निधिर्हितः ततो नो देहि जीवसे ततो नो धेहि भेषज ततो नो मह आवह वात आवातु भेषज मयो भोन् नो हृदे प्रण आयोगं सितारिषते इन्द्रस्य गृहसितं त्वा प्रपद्ये स गुस्सा स्वाहा अहयन्मे अस्ति तेन प्रपद्ये भुवः प्रपद्ये सुवः प्रपद्ये भुवः सुवः प्रपद्ये वायुं प्रपद्ये नात्ता देवतां प्रपद्ये स्वानमाखनम् प्रपद्ये प्रजापते ब्रह्मकोशं ब्रह्म प्रपद्य ॐ प्रपद्ये अन्तरिक्षम् अवर्वन्तरं बृहदग्नय पर्वतश्च यजावात स्वस्त्या स्वस्ति मान्तया स्वस्त्या स्वस्ति मानसानि प्राणापानौ मृत्युर्मापातं प्राणापानौ मामाहारेष्टं मयि मेधा मयि प्रजा मयि यज्ञस्ते दधातु मयि मेधा मयि प्रजा मयीन्द्रयेन्द्रियं दधातु मयि मेधा
मजे प्रजा महेश्वर्य भ्राज दधातु युभिरक्त परिपादमस्मानरिष्टे भिरश्मिना सौभागे भी तन्न मित्र वर्ण महंत मदित सिंध पृथ्वी कयान क्षेत्र अभवदोति सदा वृध सखा या सचिष्ठया भृता स्वा सत्यमदाना मगं हेष्ठ मत्सदन्धसः चिदारुजेव सु अभिशुनः सखेना पविता जरिद्रोणा शतम् भवस्योतिभिः वयस्वपर्णा उपसे दुरेन्द्रं प्रियमे धारिषय नाधमानाः अमध्वान्तमो नो हि पुर्धि चक्षत्वमध्यस्मान् निधये बद्धान शर्णो देवीरवेष्टय आपो भवन्तु वेतये संयोरभिश्रवन्तु नः ईशानामार्याणाम् क्षयन्ति चर्षणीना अपयाचामि भेषज मित्रा न आप औषधय सन्तु धर्मित्रास् अस्मै भूयास्मान् द्वेष्टियञ्च वयम् स्माः आपोहिष्ठामयो भुवस्तान ऊर्जे दधातन महेरणाय चक्षसे यो वशिवतमो रसस्तस्य भाजयते हनः सतेरिव मातरः तस्मा अरङ्गमामवो यस्य क्षयाय जिन्वथा अपजनय चनः पृथिवी शान्ता साग्निना शान्ता सा मे शान्ता शुचगं समयतु अन्तरिक्षगं शान्तं तद्वायुना शान्तं तन्मे शान्तगं शुचगं समयतु शान्ता सादित्येन शान्ता सा मे शान्ता शुचगं समयतु पृथिवी शान्तिरन्तरिक्षगं शान्तिर्द्योः शान्तिर्दिश शान्तिरवान्तरदिशा शान्तिरग्निः शान्तिर्वायुः शान्तिरादित्यः शान्तिर्नक्षत्राणि शान्तिरापः शान्तिरौषधयः शान्तिर्वनस्पतयः शान्तिर्गो शान्तिरजा शान्ति
Indrasvasante Purushasante Brahmasante Brahmanasante Shantirevasante Shantirme Astu Shantihi Sajahakam Shantya Sarva Shantya Makyam Vipade Chatushpade Tashantin Karami Shantirme Astu Shantihi Dehasrishchakrishcha dhritishcha tapamedha pratishtha Shraddha satyam dharmaschaitani mottishthantamano tishthantamama Gashrishchakrishcha dhritishcha tapamedha Pradishtha Shraddha Satyam Dharmaschaitani Mamahasishuho Udayusha Svayusha Dushadhinago Rasenat Patyanyasya Sutmena Dattha Amritagum Anu Tachakshar Devahidam Purastaccha Kramucharate Pasyema Saradas Satan Jivema Saradas Satan Nandama Saradas Satan Madama Saradas Satan Bhavama Saradas Satagam Srinavama Saradas Satam Prabhavama Saradas Satam Ajitas Yama Saradas Satam Yaccha Suryan Drishe Yavudagan Mahatur Navat Vibhrajamana sarirasya madhyat Samavrisha bholohita kshasur Yavipaschen manasapunato Brahmanascha tinyasi brahmana anistho Brahmana avapanamasidharitayam prithivi Brahmana mahidharitamene namaha Antarikshandivam dadhara prithivi gamsadeva Yadaham vedatadaham dharayani mamadvedodhi Visrasate Medhamanishe mavishatakam samichi bhotasya bhavya Yavarudhyai sarvamayurayani sarvamayurayani Abhirgir bhiryadato navunamapyayaya harivo Vartamanaha Vedastotrabhya mahiga Trarujasi bhoyeshtha bhajo Adhate Syama Brahma Pravadit Patanno Mahasi Om Shanti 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 Ikshamya Akhya Syamaha Varnaswaraha Atrabalam Samasantanaha Yityuktasi Ikshadhyayaha Sahanau Yashaha Sahanau Brahma Varchasam Achadasagam Hidaya Upanishadam
व्याख्यास्यामः पञ्चस्वधिकरणेषु अभिलोकमधि ज्योतिषमधि वेद्यमधि प्रजमध्यात्मा मह सगंहिता इत्याचक्षते अथाधिलोक पृथिवी पूर्वरूपं योरत्तररूपं आकाशसन्धिः वायसन्धाने इत्यधिलोकं अथाधिज्योतिष अग्निपूर्वरूपम् आदित्य उत्तररूपम् आपसन्धिः विद्युतसन्धान यद्यधिज्योतिष अथाधिविद्या आचार्यः पूर्वरूपम् देवास्युत्तररूपम् विद्यासन्धिः प्रवचनगं सन्धान यद्यधिविद्या अथाधि प्रजा माता पूर्वरूपम् पितोत्तररूपम् प्रजासन्धिः प्रजननगं सन्धान यद्यधि प्रजा अथाध्यात्मा अधराहणपूर्वरूपम् उत्तराहणरुत्तररूपम् वाक्सन्धिः यद्यध्यात्मा इति मामः सकं हिताः य एव मे तामः सकं हिता व्याख्याता वेदा संहीयते प्रजया पशुभिः ब्रह्मवर्चसेनान्नाद्येन सुवर्येण लोकेन छन्दसा मृषभो विश्वरूपः छन्दोभ्योऽध्यवृता सम्बभूव इन्द्रो मेधया स्पृणात् अमृतश्च देवधारणो भूयासं शरीरं मे विचर्षण जिह्वा मे मधुमत्तमार्णाभ्यां भूरिविश्रुव ब्रह्मण कोशोऽसि मेधया पिहितः कृतं मे गोपाया वहन्ति वितन्वाना सर्वाणा चिरमात्मनः वासगंसि मम गावश्च अन्नपाने च सर्वदा ततो मे श्रियमावः ॐ पशुभिः सह स्वाहा आमायन्तु ब्रह्मचारिण स्वाहा यशोजने सानि स्वाहा श्रेयान् वश्च सोऽसानि स्वाहा त्वा भगप्रविशानि स्वाहा भगप्रविश स्वाहा तस्मै सहस्रसाखे भगाहं द्वजि मृगे स्वाहा यथा प्रवतायन्ते यथा मासा अहज्जरम् एवं मां ब्रह्मचारिणः आतरायन्तु सर्वत स्वाहा देवेशासि प्रमाभाहि प्रमापद्य स्वा भूर्भुवस्वरिति वा
येतास्तिस्रव्याहृतयः आसामोहस्मैतां चतुर्थे महाचमस्यः प्रवेदयते महायते तद्ब्रह्मा आत्मा अन्धा अन्यन्या देवताः अयं लोकः भुवैत्यन्तरिक्षं सुवरित्यसौ लोकः इत्यादित्याः आदित्येन वाव सर्वे लोका महीयन्ते भूरिति वा अग्निः भुव इति वायुः सुवरित्यादित्य मह इति चन्द्रमाः चन्द्रमसा वाव सर्वाणि ज्योतिगंषि महीयन्ते भूरिदिवार्चः भुवैति सामानि सुवरिति यजोगंषि मह इति ब्रह्मणा वाव सर्वे वेदा महीयन्ते भूरिति वै प्राणः भव इत्यपानः भवति व्यानः मह इत्यन्नम् अन्नेन वाव सर्वे प्राणा महीयन्ते वावायेतश्चतस्रश्चतुर्धा चतस्रश्चतस्र व्याहृतयः आयो आकाशः तस्मिन्नयं पुरुषो मनोमयः अमृतो हिरण्मयः अन्तरेण तालोके एषस्तन इव परं पदे सेन्द्रयोनिः यत्र सौके शान्त विवर्तते व्यपक्यशीर्षकपाले भूरित्यग्नौ प्रतिष्ठति भुव इति वायौ सुवरित्यादित्ये मह इति ब्रह्मणे आप्नोति स्वराज्यम् आप्नोति मनसस्पतिम् वाक्पतिश्चक्षुष्पतिः श्रोत्रपतिर्विज्ञानपतिः एतत्ततो भवति आकाशशरीरं ब्रह्म सत्यात्मप्राणारामं मन आनन्दम् शान्तिसमृद्धममृतम् इति प्राचीनयज्ञोपास्व पृथिव्यन्तरिक्षन्दिशो वान्तरदिशाः अङ्गेर्वायुरादित्यश्चन्द्रमा नक्षत्राणि आपोषधयो वनस्पदय आकाश आत्मा इत्यभिभूतम् अथाध्यात्मा प्राणव्यानम्
पान उदान समानः सक्षस्रात्र मनोवाक्त्वक् ममागुं सद्यस्रावस्थिमज्जा एतदधिविधाय ऋषिरवोचते इदगुं सर्वं पान्ते नैव पान्तगस्प्रणाते ते ओमिति ब्रह्मा ओमिधिरगुं सर्वं ओमित्येतदनुकृतिहस्पवा अप्यस्रावयेत्यस्रावयन्ति ओमिति सामानि गायन्ति ओगुं सोमिति शस्त्राणि सगुंसन्ति ओमित्यध्वर्यो प्रतिघरं प्रतिगृह्णाति ओमिति ब्रह्मा प्रसौति ओमित्यग्निहोत्रमनुजानाति ओमिति ब्राह्मणः प्रवक्ष्यन्नाः ब्रह्मोपाप्नवानीति ब्रह्मैवोपाप्नोति ऋतं च स्वाध्याय प्रवचने च सत्यं च स्वाध्याय प्रवचने च तपश्च स्वाध्याय प्रवचने च नमश्च स्वाध्याय प्रवचने च समश्च स्वाध्याय प्रवचने च अग्नयश्च स्वाध्याय प्रवचने च अग्निहोत्रं च स्वाध्याय प्रवचने च अतिथयश्च स्वाध्याय प्रवचने च मानुषं च स्वाध्याय प्रवचने च प्रजा च स्वाध्याय प्रवचने च प्रजनश्च स्वाध्याय प्रवचने च प्रजातिश्च स्वाध्याय प्रवचने च सत्यमिति सत्यवचाराधीतरः तप इति तपो नित्यपौरुषेष्टिः स्वाध्याय प्रवचने ये वेति नागो मौद्गल्याः तद्धि तपस्तद्धि तपः अहं वृक्षस्य रेरिव एते पृष्ठं गिरेरिव ऊर्ध्ववपित्रो वाजिनेव स्वमृतमस्मि द्रविणकं सवर्चस मेधा अमृत क्षिताः इति त्रिसङ्गार्वेदानुवचन वेदमनोच्याचार्यन्ते वासिन मनुषास्ति सत्यं वदा धर्मं चरा स्वाध्यायान् मा प्रमादः आचार्याय प्रिगन्धनमाहृत्य प्रजातन्तु मा व्यवच्छेत्सीः सत्यान्न प्रमादितव्यम् मान्न प्रमादितव्यम् कुशलान्न प्रमादितव्यम् न प्रमदितव्यम् स्वाध्याय प्रवचनाभ्यान्न प्रमदितव्यम् देवपितृकार्याभ्यान्न
प्रमतितव्यम् मातृदेवो भव पितृदेवो भव आचार्यदेवो भव अतिथिदेवो भव यान्यनवद्यानि कर्माणि तानि सेवितव्यानि नो इतराणि यान्यस्माकं सुचरितानि तानि त्वयापास्यानि नो इतराणि ते केचास्मच्छ्रेयागं स ब्राह्मणाः तेषां त्वयासिनेन प्रश्वसितव्यम् मेलम् కమ్మని మీన ఈ గంధము నీ మేని తావి కంటే నెక్కుడా గంధము పూసే వేలి కమ్మని మీన ఈ గంధము నీ మేని తావి కంటే నెక్కుడా చూచే వేలే అప్పటప్పటికి అద్దము నీ మోము కంటే అపురూపమా అద్దము చూచే వేలే అప్పటప్పటికి అద్దము నీ మోము కంటే అపురూపమా కమ్మని మేనా ఈ గంధము నీ మేని తావి కంటే నెక్కుడా బంగారు విట్టే వేలి పడతి నీ మేనింద బంగారు నీ తను కాంతి ప్రతి వచ్చినా బంగారు వెట్టే వేలే పడతి నీ మేనింద బంగారు నీ తను కాంతి ప్రతి వచ్చిన ఉంగరాలేటికి నీ ఒడికప్పు వేళ ఉంగరాలేటికి నీ ఒడికప్పు వేళ వెంగళి మణులోని వేలి గోర బోలునా వెంగళి మణులోని వేలి గోర బోలునా గంధము పూసే వేలి కమ్మని మేనా ఈ గంధము నీ మేని తావి కంటే నెక్కుడా సవరమేటికినే జడియు నీ నెరులకు సవరము నీ కొప్పు సరివచ్చినా సవరమేటికినే జడియు నీ నెరులకు సవరము నీ కొప్పు సరివచ్చినా ఇవల జవులు నీకు నేలే వేంకటపతి సవరని తెమ్మోవి చవి కంటే నా ఇవల జవులు నీకు గంధము పూసే వేలి కమ్మని మీనా ఈ గంధము నీ మేని తావి కంటే నెక్కుడా గంధము పూసే వేలి కమ్మని మీనా